श्री स्वामी समर्थ जय जय स्वामी समर्थ ओम श्री दुर्गाय नमहा गुढीपाडवा ते रामनवमी चैत्र नवरात्र आपण सर्वजण साजरी करत आहोत चैत्र नवरात्रीमध्ये आपल्याला आपल्या कुलदेवतेची सेवा करायची आहे आपल्या कुलदेवीचं स्मरण करून पुढे जी स्तोत्र दिलेली आहेत जे मंत्र दिलेले आहेत ते सोबत पठण करा आपली एखादी मनोकामना असेल तर ही सेवा संकल्प करून करा कुलदेवीच्या कृपा आशीर्वादानं आपल्या सर्वांच्या सर्व मनोकामना पूर्ण होतील चला तर स्तोत्र मंत्र साधना सुरू करूया श्री स्तोत्र श्री गणेशाय नमः श्री दुर्गाय नम नगरात प्रवेशले पंडुनंदन तो देखिले दुर्गास्थान धर्मराज करिस्तमन जगदंबेचे ते धवा जय जय दुर्गे भुवनेश्वरी यशोदा जयदुर्गे इंदिरा यशोदागर्भसम्भवकुमारि सहोदरी नारायणी चंडिके अम्बिके जय जय जयदुर्गे जगदम्बे विश्वकुटुम्बिनि मलस्फूर्तिप्रणवरूपिणि ब्रह्मानन्दप्रददायिनि चिद्विलासिनि अम्बिके तु जय जय धराधर कुमारी धराधरकुमारि सौभाग्यगङ्गे त्रिपुरसुन्दरि हेरम्बजननि अन्तरि प्रवेशितु आमसे भक्तहृदयारविन्दभ्रमरि तुझे कृपा बड़े निर्धारी अतिमूढ़ काव्य रचना करी अद्भुत तुझी ये तुझिए कृपावलोकनेरुण गर्भासीयन पांगुकिलमन दूरपंथे जाऊनी जन्मादारभ्यजो मुका होय वाचस्पति समान बोलका तू स्वानंद सरोवर होसी भाविका सुप्रसन्न ब्रह्मानंदे जननी तव कृपेची नौका करुणि दुस्तरभव सिंधु उल्लुघनी निवृत्ति तटाजाइजे जय जय आदिकुमारी के जय जय सकल सौभाग्यदायिके जगदंबिके मल प्रकृति के जय जय भार्गव प्रिय भवानी भयनाशके भक्तवरदायिनी त्रिपुर सुंदरी महामाये जय जय आनंद कासार मरािके पद्मनयने दुरीतवन पावकेदतापमोचके सर्व्यापक मृा शिवमानस के जयचातुर्यचंपक शुंभ दैत्यांतके निज के, दैत्यांत के।, के अपरणे तव मुख कमल शोभा इंदु गेले इंदुबिंबगेलेि ब्रह्मादिदेव बाले तानंदसदिशि जीवशिव शिव बाल के अंबे वां निर्मी जीव जीवन नोखे मनो निपलावर शिव तुझे स्मरणी स्मरणे सवचित म्हण पद स्वानंदपदियेत तुझे कृपेने जननीये मेळव पंचभूताचा मेळ त्वारचिला रचिला गोळ इच्छा पर्तता तत्काळ क्षणे अनंत बालादित्य अनंतश्रेणी तव प्रभे गेल्या लपोनी सकल सौभाग्य सौभाग्यशुभ कल्याणी रमारमणवरप्रदे जयशंकरंभ स्तंभे आदिमा आत्म्रिए सकलारंभे मूल प्रकृति जय करुणा अनंत भक्तपालके गुणभरीते आदि आदिमा अन्नपूर्णे तू सच्चिदानंद चराचर व्यापिनी स्वर्गस्थित हितकारिणी भवमोचनी ब्रह्मानन्दे ऐकोनी धर्माचे स्तवन जाहली प्रसन्न मणे तुंसे शत्रुसंहारिन राज्यस्तापिन धर्माचे तुम्ही वास वासकराये थे पावती समस्त सुख अद्भुततुम्भाहोय त्वां जे स्तोत्र केले पूर्ण करिती पठन त्याचे सर्वकामनापूर्विण सदा रक्षिण अन्तर्वाय इति श्रीयुधिष्ठिर्विरचितं श्रीदुर्गास्तोत्रं सम्पूर्णं श्रीस्वामी समर्थ कुञ्जिकास्तोत्र श्रीगणेशाय नमः ॐ अस्य श्रीकुञ्जिकास्तोत्रमन्त्रस्य सदाशिवर्षिः अनुष्टुप्छन्दः श्रीत्रिगुणात्मिका देवता ॐ ऐं बीजम् ॐ ह्रीं शक्तिः ॐ क्लीं किलकं मम सर्वाभीष्टसिद्ध्यर्थे जपे विनियोगः शिव उवाच शृणुदेवी प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्ततं येन मन्त्रप्रभावेन चण्डीजापः शुभो भवेत् न ना कवचं नार्गलास्तोत्रं किलकं न ना रहस्यकं न ना सूक्तं नापि वा ध्यानं न न्यासो न वार्चनम् कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत् अतिगुह्यतरं देवी देवानामपि दुर्लभं गोपनीयं प्रयत्नेन स्वयोनीरिव पार्वती मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठमात्रेण संसिद्धेत् कुञ्जिकास्तोत्रमुत्ततम् ॐ श्रुं श्रुं शृं षं भट् ऐं ह्रीं क्लीं ज्वल् उज्ज्वल प्रज्वल ह्रीं ह्रीं क्लीं स्रावय स्रावय शापं नाशय नाशय श्रीं श्रीं जुं सः स्रावय आदय स्वाहा ॐ श्रीं हुं क्लीं ग्लां जुं सः मन्त्रं उज्ज्वलमन्त्रं हं सं लं क्षं फट् स्वाहा नमस्ते रुद्ररूपाय नमस्ते मधुमर्दिनि नमः कैटवनाशिन्ने नमस्ते महिषार्दिनि नमस्ते शुम्भहन्त्रे च निशुम्भासुरसूदिनि नमस्ते जाग्रते देवि जपे सिद्धिं कुरुष्व मे अङ्कारिसृष्टिरूपिण्ये हृङ्कारिप्रतिपालिका क्लिं कालिं कालरूपिण्ये बीजरूपे नमोऽस्तु ते चामुण्डाचण्डरूपाच इङ्कारिवरदायिनी विचेत्वभयदा नित्यं नमस्ते मन्त्ररूपिणि धां धीं धुं धुर्जटे पत्नीं वां हीं वागीश्वरी तथा क्रां क्रीं क्रुं कुञ्जिका देवी श्रां श्रीं श्रुं मे शुभं कुरु हुं हुं हुङ्काररूपिणे ज्रां ज्रीं ज्रुं भालनादिनिं भ्रां भ्रीं भ्रूं भैरवीं भद्रे भवाने ते नमो नमः ॐ अं कं चं टं तं पं सां विदुरां विदुरां मिमर्दय विमर्दय ह्रीं क्षां क्षीं श्रीं जीवय जीवे त्रोटय त्रोटय जम्भय जम्भय दीपय मोचय मोचय हुं फट् ज्रां वौषट् ऐं ह्रीं क्लीं रञ्जय रञ्जय सञ्जय सञ्जय गुञ्जय गुञ्जय बन्धये बन्धये भ्रां भ्रीं भ्रूं भैरवि भद्रे सङ्कुलसञ्चलत्रोटे त्रोटे, त्रोटे म्लिं स्वाहा पां पिं पुं पार्वती पूर्णा खां खीं खुं खेचरी तथा म्लां म्लिं ्लुं मूलविस्तीर्णा कुञ्जिकास्तोत्रहेतवे अभक्ताय न दातव्यं गोपितं रक्षपार्वती विहीना कुञ्जिकादेव्या यस्तु सप्तशतीं पठेत् न तस्य जायते रुदितं तथा इति श्रीडामरतन्त्रे ईश्वरपार्वतीसंवादे कुञ्जिकास्तोत्रसम्पूर्णं श्रीस्वामी समर्थ ॐ श्रीरेणुकादेवे नमः श्रीसूक्त हरि हिरण्यवर्णाम् हरिणीम् सुवर्ण रजतस्रजाम् चन्द्राम् हिरण्ययीम् लक्ष्मीम् जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीम् यस्यां हिरण्यं विन्देयम् गामश्वं पुरुषाणहम् अश्वपूर्वां रथमध्याम् हस्तिनाथप्रबोधिनीम् श्रियम् देविमुपभये श्रीर्मा देवी देविजूषताम् कांसुस्मिता हिरण्यप्राकाराम् मार्द्राम् ज्वलन्तीं तृप्ताम् तर्पयन्तीम् पद्मेस्तीताम् पद्मवर्णां तामिहोपभये श्रियम् चन्द्राप्रभासाम् यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदाराम् तां पद्मिनिमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां ऋणे आदित्यवर्णे तपसो वनस्पतिस्तव रुक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपेतु मां देवसख कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे क्षुत्पीपासामलाम् ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभुतिं समृद्धिं च सर्वा मे ग्रहात् गन्धद्वाराम् दुरादर्शाम् नित्यपुष्टाम् करिषिणीम् ईश्वरीम् सर्वभूतानां तामिहोपभये श्रियम् मनसः काममाकुतिम् वाचः सत्यमशीमहि पशुरां रूपमन्नस्य मयि श्री श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव करदम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आप स्रजन्तु स्निग्धानि चिक्लितवस मे ग्रहे निचदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीम् चन्द्राम् हिरणमयीं लक्ष्मीम् जातवेदुमावह आर्द्रां यः कर्णीं यष्टिं सुवर्णां हेममालिनीम् सूर्यां हिरणमयीं लक्ष्मीम् आवह ताम् जात आवह, ताम आवह जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यं प्रभुतम् गाव दास्युष्वान् विन्देयम् पुरुषानहम् यः शुचिप्रयतो भूत्वा जुहियादाजमन्वहं सूक्तं पञ्चदशर्चञ्च च श्रीकामः सततं जपेत् फलश्रुति पद्मानने पद्म उरु पद्माक्षि पद्मसम्भवे तनमे भजसि पद्माक्षि येन सौख्यं लभाम्यहम् अश्वदाय गोदाय धनधाय महाधने धनमे लभतां देवि सर्वकामाञ्च देहि मे पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलाताक्षि विश्वप्रिये विष्णु विष्णुमनोऽनुकूले त्वत्पादपद्ममयि सन्निधत्सव पुत्रं पौत्रं धनं धान्यं हस्यश्वादिगवैरथं प्रजानां भवसि माता अयुष्मतं करोतु मे धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनम् अस्तु मे यम सोमं पिबं सोमं पिबतु रुत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्यं न ना लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सरसीजनीलये सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूते करिप्रसीद मह्यम विष्णुपत्नीं क्षमां देवि माधवीं माधवप्रियां लक्ष्मीप्रियसखीं देवि नमामच्युत्वल्लवां महालक्ष्मी च विद्महे विष्णुपत्ने च धीमहि तन्नो लक्ष्मीः प्रचोदयात् श्रीवर्चस्वमायुश्वमारोग्यमाभिधात् शोभमानं मह्यते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः इति श्रीसूक्तम् श्रीस्वामी समर्थ नवारणौ मन्त्र ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय ॐ ऐं ह्रीं क्लीं चामुण्डाय ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे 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 ॐ ऐं ह्रीं क्लीं चामुण्डाय ॐ ऐं ह्रीं क्लीं चामुण्डाय ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे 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 ॐ ऐं ह्रीं क्लीं चामुण्डाय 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 विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ <Om> ऐं <आयं> ह्रीं क्लीं चामुण्डाय ॐ ऐं ह्रीं क्लीं चामुण्डाय ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे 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 ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चै ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चै ऐं ह्रीं क्लीं चामुण्डाय विच्चै ॐ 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 ऐं ह्रीं क्लीं चामुण्डाय ॐ ऐं ह्रीं क्लीं चामुण्डाय ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चै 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 ॐ ऐं ह्रीं क्लीं चामुण्डाय ॐ ऐं ह्रीं क्लीं चामुण्डाय ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे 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 ॐ मैं ह्रीं क्लीं चामुण्डाय ॐ मैं ह्रीं क्लीं चामुण्डाय ॐ मैं ह्रीं क्लीं चामुण्डाय विच्चै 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 ॐ मैं ह्रीं क्लीं चामुण्डाय ॐ मैं ह्रीं क्लीं चामुण्डाय ॐ मैं ह्रीं क्लीं चामुण्डाय विच्चै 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 ॐ मैं ह्रीं क्लीं चामुण्डाय ॐ मैं ह्रीं क्लीं चामुण्डाय ॐ मैं ह्रीं क्लीं चामुण्डाय विच्चै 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 ॐ ऐं ह्रीं क्लीं चामुण्डाय ॐ ऐं ह्रीं क्लीं चामुण्डाय ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे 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 ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चै ऐं ह्रीं क्लीं चामुण्डाय विच्चै ऐं ह्रीं क्लीं चामुण्डाय विच्चै ॐ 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 ऐं ह्रीं क्लीं चामुण्डाय विच्चै ऐं ह्रीं क्लीं चामुण्डाय विच्चै ॐ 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 मैं ह्रीं क्लीं चामुण्डाय विच्चै मैं ह्रीं क्लीं चामुण्डाय विच्चै मैं ह्रीं क्लीं चामुण्डाय विच्चै ॐ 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 मैं ह्रीं क्लीं चामुण्डाय ॐ मैं ह्रीं क्लीं चामुण्डाय ॐ मैं ह्रीं क्लीं चामुण्डाय विच्चै ॐ मैं ह्रीं क्लीं चामुण्डाय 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 विच्चै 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 ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चै ॐ ऐं ह्रीं क्लीं